लिब्रियोफिस कैल्क शीट्स् कक्षैः च सह कार्यम् इत्यस्मिन् मौखिकपाठे स्वागतम्। पाठेऽस्मिन् पठामः स्तम्भस्य पङ्क्तेः च निवेशनम् उच्छेदनं च, शीट्स् इत्येषां निवेशनम् उच्छेदनं च, तेषां नाम्नः नवीकरणं च। वयमत्र ऑपरेटिंग सिस्टम त्वेन उबुन्तु लिनक्स 10.4 लिब्रियोफिस सम्पुट संस्करणं 334 च उपयुञ्ज्महे। तर्हि स्प्रेडशीट् मध्ये पङ्क्तिः स्तम्भः च कथं निवेशनीयः इत्यनेन अस्माकं पाठम् आरभामहे। अस्माकं पर्सनल फाइनान्स ट्रैकर.ods सञ्चिकाम् उद्घाटयामः। पङ्क्तिस्तम्भयोः एकैकशः वर्गशः वा निवेशनं शक्यम्। स्प्रेडशीट् मध्ये एकां पङ्क्तिं स्तम्भं वा निवेशयितुं प्रथमं कक्षं स्तम्भं पङ्क्तिं वा चिनोतु यत्र भवान् निवेशितं नूतनं स्तम्भं पङ्क्तिं वा इच्छति। यथा अस्मत् पर्सनल फाइनान्स ट्रैकर.ods सञ्चिकायां प्रथमपङ्क्तौ कुत्रचित् नुदामः। अहं यस्मिन् कोस्ट इति लिखितमस्ति तं कक्षं नुदामि। अधुना मेन्यू बार मध्ये इन्सर्ट् पर्यायं ततः च रोव्स नुदतु। वयं पश्यामः यत् चितायाः पङ्क्तेः उपरि एव नूतना पङ्क्तिः निविष्टा। तथैव नूतनस्तम्भनिवेशनाय मेन्यू बार मध्ये इन्सर्ट् पिञ्जं नुदतु, कॉलम्न्स् नुदतु च। भवान् पश्यति यत् चितस्य स्तम्भस्य पूर्वं नूतनः स्तम्भः निविष्टः। अधुना अस्माभिः कृतं परिवर्तनम् अपाकुर्मः। यदि भवता स्तम्भस्य ज्ञापकवर्णक्रमं नुदित्वा तत् स्तम्भः चितः अथवा पङ्क्तेः ज्ञापकक्रमाङ्कं नुदित्वा तत् पङ्क्तिः चिता, तर्हि नूतनं स्तम्भं पङ्क्तिं वा योक्तुं दक्षिणेन नुदतु, अपि च आविर्भवति ड्रॉप डाउन मेनु मध्ये इन्सर्ट् कॉलम्न्स् इन्सर्ट् रोव्स वा पर्यायं चिनोतु। अथवा केवलं कर्सरेण एकं कक्षं नुदित्वा तं चिनोतु, ततः दक्षिणेन नुदतु, इन्सर्ट् पर्यायं चिनोतु च। भवान् ईदृशं संवादपिटकं द्रक्ष्यति। पङ्क्तिं स्तम्भं वा योक्तुं एन्टायर् रो अथवा एन्टायर् कॉलम पर्यायं चिनोतु। युगपदेव अनेकान् स्तम्भान् पङ्क्तिः वा निवेशयितुम् अस्माभिः प्रथमकक्षे मूषकस्य वामपिञ्जं धृत्वा एव यावन्तः ज्ञापकाः कक्षाः आवश्यकाः तावत्सु कर्षित्वा यथेष्टं संख्यया पङ्क्तयः स्तम्भाः वा प्रकाशनीयाः। अत्र अस्माभिः 4 कक्षाः प्रकाशिताः। नूतनां पङ्क्तिं स्तम्भं वा योक्तुं चर्चितपद्धतिषु एकाम् अनुसरतु। अहं नूतनां पङ्क्तिं योक्तुम् इच्छामि, अतः अहं सिलेक्शन उपरि दक्षिणेन नुदामि, इन्सर्ट् पर्यायं चिनोमि च। अग्रे अहं एन्टायर् रो पर्यायं चिनोमि, ओके पिञ्जं नुदतु। लक्षयतु यत् चितानां पङ्क्तीनां प्रथमायाः उपरि नूतनाः 4 पङ्क्तयः निविष्टाः। अग्रे वयम् एकैकशः वर्गशः वा स्तम्भाः कथम् उच्छेत्तव्याः इति पठामः। एकं स्तम्भं पङ्क्तिं वा उच्छेत्तुं प्रथमं यं स्तम्भं पङ्क्तिं वा भवान् उच्छेत्तुम् इच्छति तं चिनोतु। यथा यस्मिन् लाण्ड्री इति लिखितमस्ति तं स्तम्भं वयम् उच्छेत्तुम् इच्छामः चेत् प्रथमं तत् स्तम्भस्थं कक्षं नुदित्वा तं चिनोतु। अधुना कक्षं दक्षिणेन नुदतु, डिलीट पर्यायं नुदतु च। डिलीट सेल्स् इति शीर्षकेण सह एकः संवादपिटकः आविर्भवति। अधुना शिफ्ट सेल्स् अप् पर्यायं नुदतु, ततश्च ओके पिञ्जं नुदतु। भवान् पश्यति यत् कक्षः उच्छिन्नः, तस्य अधस्थाः कक्षाः उपरि सृताः च। इदं परिवर्तनम् अपाकुर्मः। अधुना युगपद् अनेकाः स्तम्भाः पङ्क्तयः वा कथम् उच्छेत्तव्याः इति पठामः। यथा यस्मिन् मिसलेनियस इति लिखितमस्ति तां पङ्क्तिं वयम् उच्छेत्तुम् इच्छामः चेत् प्रथमं तत् सूचकं 6 क्रमाङ्कस्थं कक्षं चिनोतु। अधुना एतत् कक्षं मूषकस्य वामपिञ्जेन नुदन् भवतु। सम्पूर्ण पङ्क्तिपर्यन्तं तं कर्षतु अथवा उच्छेत्तुम् इष्टं पङ्क्तिक्रमाङ्कं नुदतु। सम्पूर्णा पङ्क्तिः प्रकाशिता भवेत्। कक्षं दक्षिणेन नुदतु, ततश्च डिलीट पर्यायं नुदतु। डिलीट सेल्स् इति शीर्षकेण सह संवादपिटकः आविर्भवति। अधुना शिफ्ट सेल्स् अप् पर्यायं ततः च ओके पिञ्जं नुदतु। भवान् पश्यति यत् सम्पूर्णा पङ्क्तिः उच्छिन्ना, तस्याः अधस्था पङ्क्तिः च उपरि सृता।
तथैव वयं पङ्क्तिम् इव स्तम्भान् चित्वा तान् उच्छेत्तुं शक्नुमः। कृतं परिवर्तनम् अपाकुर्मः। शीट् मध्ये पङ्क्ति स्तम्भयोः निवेशनम् उच्छेदनं च इति पठनानन्तरं काल्क मध्ये शीट् निवेशनम् उच्छेदनं च कथम् इति पठामः। काल्क मध्ये नूतनं शीट् निवेशयितुं नैकाः मार्गाः सन्ति। वयं तेषु प्रत्येकम् एकैकशः पठामः। सर्वासां पद्धतीनां प्रथमं सोपानं नाम यस्य पार्श्वे नूतनं शीट् अपेक्षितं तद् शीट् चयनं। मेनु बार मध्ये इन्सर्ट् पर्यायं नुदतु, ततः शीट् नुदतु। इन्सर्ट् शीट् इति शीर्षकेण सह संवादपिटकः उद्घटति। अधुना विद्यमानस्य शीट् इत्यस्य पार्श्वे नूतनं शीट् निवेशयितुं आफ्टर् करेंट शीट् विकल्पिकां चिनुमः। नेम क्षेत्रे अस्माकं नूतनस्य शीट् इत्यस्य नाम शीट् 4 इति आविर्भवति। तत् प्रणालीनिर्मितं नाम अस्ति। भवान् इच्छति चेत् तन्नाम नवीकर्तुं शक्नोति। अधुना ओके पिञ्जं नुदतु। वयं पश्यामः यत् विद्यमानस्य शीट् इत्यस्मात् अनन्तरं नूतनं शीट् निविष्टम्। काल्क गवाक्षस्य अधस्तन वामभागस्थं विद्यमानं शीट् टैब दक्षिणेन नुदित्वा इन्सर्ट् शीट् पर्यायस्य नोदनेन नूतन शीट् निवेशनम् इति अन्या पद्धतिः। भवान् स्थितिं शीट्स् इत्येषां क्रमाङ्कं नाम चेतुं ततः च ओके पिञ्जं नुदितुं शक्नोति। इदं तदनुगुणं शीट् निवेशयेत्। विद्यमानस्य शीट् इत्यस्मात् अनन्तरं शीट् निवेशयितुम् अन्यः सरलः मार्गः नाम शीट् टैब इत्यस्य पार्श्वस्थं अधिकचिह्नेन अंकितस्य एड शीट् पिञ्जस्य नोदनम्। एतद् नोदनेन आवल्याम् अन्तिमात् शीट् इत्यस्मात् अनन्तरं नूतनं शीट् स्वतः एव निविष्टम्। नूतनं शीट् निवेशयितुम् अन्तिमा पद्धतिः नाम अधोभागे शीट् टैब मध्ये एड शीट् इति अधिकचिह्नस्य पार्श्वस्थे रिक्तस्थाने नोदनेन इन्सर्ट् शीट् संवादपिटकस्य आनयनम्। रिक्तस्थाने नोदनेन वयं पश्यामः यत् इन्सर्ट् शीट् संवादपिटकः आविर्भवति। भवान् संवादपिटके शीट् विवरणं लेखितुं शक्नोति, ततः ओके पिञ्जं नुदितुं शक्नोति। शीट् इत्यस्य निवेशनं कथमिति पठनानन्तरं वयम् अधुना पठामः काल्क मध्ये शीट् कथम् उच्छेत्तव्यम् इति। शीट्स् एकैकशः वर्गशः वा उच्छेत्तुं शक्यानि। तद् एकैकशः उच्छेत्तुं यत् शीट् भवान् उच्छेत्तुम् इच्छति तस्य टैब दक्षिणेन नुदतु, ततः च पॉप मेनु मध्ये डिलीट शीट् पर्यायं नुदतु, ततः च येस् पर्यायं नुदतु। भवान् पश्यति यत् शीट् उच्छिन्नम्। मेनु बार मध्ये एडिट पर्यायम् उपयुज्य विशिष्टस्य शीट् इत्यस्य उच्छेदनम् इति अन्यमार्गः। यथा यदि वयम् आवलीतः शीट् 3 उच्छेत्तुम् इच्छामः तर्हि मेनु बार मध्ये एडिट पर्यायं नुदामः, ततश्च शीट् नुदामः। अधुना पॉपअप मेनु मध्ये डिलीट पर्यायं नुदतु, ततः च येस् पर्यायं नुदतु। भवान् पश्यति यत् शीट् उच्छिन्नम्। अधुना प्रलेखे कृतानि परिवर्तनानि अपाकुर्मः। अनेकानि शीट्स् उच्छेत्तुं, यथा यदि वयं शीट् 2 शीट् 3 च उच्छेत्तुम् इच्छामः तर्हि प्रथमं शीट् 2 टैब नुदतु, ततः च कीलफलकस्थं शिफ्ट पिञ्जं नुदन्नेव शीट् 3 टैब नुदतु। अधुना टैब्स् इति एतयोः एकं दक्षिणेन नुदतु। पॉपअप मेनुतः डिलीट शीट् पर्यायं नुदतु च, ततः च येस् पर्यायं नुदतु। भवान् पश्यति यत् शीट् द्वयमपि उच्छिन्नम्। अग्रे पठितुम् अस्माभिः कृतानि परिवर्तनानि अपाकुर्मः। विशिष्टं शीट् उच्छेत्तुम् अन्यमार्गः नाम मेनु बार मध्ये एडिट पर्यायस्य उपयोगः। यथा यदि वयम् आवलीतः शीट् 6 शीट् 7 च उच्छेत्तुम् इच्छामः तर्हि मेनु बार मध्ये एडिट पर्यायं ततश्च शीट् पर्यायं नुदतु। अधुना पॉपअप मेनु मध्ये सिलेक्ट पर्यायं नुदतु। आविर्भवति संवादपिटके शीट् 6 पर्यायं नुदतु, ततः च कीलफलकस्थं शिफ्ट पिञ्जं नुदन्नेव शीट् 7 पर्यायं नुदतु। ओके पिञ्जं नुदतु। इदं ते शीट्स् चिनुयात् ये वयम् उच्छेत्तुम् इच्छामः। अधुना पुनः मेनु बार मध्ये एडिट पर्यायं नुदतु, ततः च शीट् पर्यायं नुदतु। अधुना पॉपअप मेनु मध्ये डिलीट पर्यायं नुदतु, ततश्च येस् पर्यायं नुदतु। भवान् पश्यति यत् चितानि शीट्स् उच्छिन्नानि।
Calc मध्ये शीट् उच्छेदनं पठनानन्तरं अधुना स्प्रेडशीट् मध्ये शीट् नाम कथं नवीकर्तव्यम् इति पठामः। यदि भवान् स्प्रेडशीट् मध्ये पश्यति तर्हि भिन्नानि शीट् नामानि उत्सर्गेण शीत् 1 शीत् 2 शीत् 3 इति एवं भवन्ति। एतत् केवलं कतिपयैः शीट्स् इत्येतैः सह लघु स्प्रेडशीट् निमित्तं भवति, किन्तु यदा बहूनि शीट्स् भवन्ति तदा एतत् कष्टकरं भवति। Calc अस्मत् रुचिनुसारं नाम्नः नवीकरणस्य व्यवस्थां कल्पयति। यथा वयं शीत् 4 इत्यस्य डम्प इति नामकर्तुम् इच्छामः, अधस्तनं शीत् 4 tab इति एतस्य द्विवारं नोदनेन एतत् कर्तुं शक्यम्। भवान् पश्यति यत् रिनेम शीत् इति शीर्षकेण सह संवादपिटकः उद्घटति। तत्र उत्सर्गेण शीत् 4 इति अनेन सह लेखनपिटकः अस्ति। उत्सर्गनाम उच्छिनत्तु, नूतनं शीत् नाम डम्प इति लिखतु च। ओके पिञ्जं नुदतु। भवान् पश्यति यत् शीत् 4 tab इत्यस्य डम्प इति नाम्ना नवीकरणं जातम्। शीत् 5 डम्प च उच्छिद्मः। अत्र लिब्रियोफिस Calc विषयकं स्पोकेन ट्यूटोरियल् समाप्यते। अस्माभिः पठितं संक्षेपेण स्तम्भस्य पङ्क्तेः च निवेशनम् उच्छेदनं च, शीट् निवेशनं तत् उच्छेदनं च, शीट् नाम्नः नवीकरणम्। व्यापक परीक्षा स्प्रेडशीट् practice.ods सञ्चिकाम् उद्घाटयतु। सीरियल नंबर शीर्षकस्य पङ्क्तिं चिनोतु, उच्छिनत्तु च। डिपार्टमेंट शीट् नाम्ना शीट् नवीकरोतु। अधस्तनसन्धाने उपलब्धं चलच्चित्रं पश्यतु। इदं स्पोकेन ट्यूटोरियल् प्रकल्पं संक्षेपयति। यदि भवत्सविधे उत्तमं बैण्डविड्थ नास्ति तर्हि भवान् अवारोप्य द्रष्टुं शक्नोति। स्पोकेन ट्यूटोरियल् प्रकल्पगणः स्पोकेन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयति। ऑनलाइन परीक्षाम् उत्तीर्णेभ्यः प्रमाणपत्रम् अपि ददाति। कृपया अधिकज्ञानार्थं contact@spoken-tutorial.org सम्पर्कं करोतु। स्पोकेन ट्यूटोरियल् प्रकल्पः टॉक टू अ टीचर प्रकल्पभागः। असौ नेशनल मिशन ऑन एजुकेशन थ्रू ICT MHRD भारतसर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठार्थं घाग नन्दिन्या योगदानं कृतं। सम्पर्कार्थं धन्यवादाः।